मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायतनो हरि लाभस्तेषां दयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः। नमस्कारः। ई पाठशालायां ज्योतिष गणित विषय स्नातकोत्तर विभागीयानां छात्राणां स्वागतमस्ति। इदानीं एकादशं पत्रम् अधिकृत्य तत्रापि सिद्धांत तत्वविवेकः प्रथम खंडम भवता अधीयते। पाठोयम् त्रयो विंशः। तत्र विविधकुण्डानां व्यासाधिमानानैनम् इदानीं भवता पठिष्यते। अस्य पाठस्य उद्देश्यानि सन्ति। अस्य पाठस्य अध्ययनेन भवान् वृत्तकुण्डे व्यासानयनं कर्तुं समर्थः प्रभविष्यति। अर्धचन्द्राकृति कुण्डव्यासानयने चतुरः भविष्यति। समत्रिभुजकुण्डे व्यासानयनं प्रतिपादयितुं दक्षो भविष्यति। द्वितीययोनिकुण्डे व्यासभुजयोः आनयने सक्षमः भविष्यति। अपि च षडस्रकुण्डस्य भुजानयनं प्रतिपादयितुं निपुणः भविष्यति। सप्तास्रकुण्डे फलाद्व्यासानयने चातुर्यम् आगमिष्यति। सप्तास्रकुण्डे व्यासभुजयोः आनयनं प्रतिपादयितुं सक्षमः भविष्यति। योनिकुण्डरचनां वर्णयितुं सक्षमः भविष्यति भवान्। पाठपरिचयः। अस्मिन् पाठे आदौ वृत्तकुण्डे व्यासानयनम् इति सम्यक्तया वर्णितमस्ति। अर्धार्धचन्द्राकृतिकुण्डव्यासानयनम् इति विशेषरूपेण प्रदर्शितम् अत्र। समत्रिभुजकुण्डे व्यासानयनम् इति सम्यक्तया कथितम्। अथ द्वितीययोनिकुण्डे व्यासभुजयोः आनयनम् इति विशेषरूपेण प्रदर्शितम् अत्र। अत्र षडस्त्रिकुण्डस्य विशेषरूपेण प्रदर्शनं विहितम्। षडस्त्रिकुण्डस्य भुजानयनम् इति वर्णितम् अत्र। समपञ्चास्त्रकुण्डे फलाद् व्यासानयनम् इत्यपि कथितम् अत्र। ततः सप्तास्त्रकुण्डे व्यासभुजयोः आनयनम् इति सम्यक्तया वर्णितम् अत्र। स्वार्षागमे वेदब्राह्मणाद् प्रोक्ताः या दिक् तस्यां स्थितानि तदभिमुखानि यानि कुण्डानि मया कथितानि तानि सत्फलार्थं श्रुतिस्मृत्युदितफलप्राप्त्यर्थम् अम्बुना जलेन समीकृतायां शुद्धावनौ संकुलोष्ठकीलकादिरहितभूमौ वा पवित्रभूमौ तज्ज्ञैः बुधैः कार्याणि यथोदितक्षेत्रफलस्य मानेन अभीष्टकुण्डफलस्य सम्यक् प्रदर्शनार्थं मया अयं यत्नः कृतः अस्ति। इह तत्रत्यः कुण्डीयः यः विशेषः अवशिष्टः स च पण्डितेन अन्यतन्त्रात् कुण्डार्क कुण्डप्रभाकरादितः ज्ञातव्यः इति। तत्र तावत् कुण्डप्रभेदेन फलप्रभेदः उक्तः पुरश्चर्जाण्वे द्वितीयतरङ्के। अनेकदोषं वै कुण्डं मानं न्यूनाधिकं यदि तस्मात् सम्यक् परीक्षेदं कर्तव्यं सुमिच्छता। अत्र फलानि तत्रैव कार्यभेदेन नोक्तानि। सर्वासिद्धिकर
मम बुधि कोणम पुत्रदम मनसिजावथ मनसिजावसथान्तम अर्धचंद्र सदृशम सुभदम स्या दग्नि कोण परिवर्धन हेतु शांति कर्मणि भवेत सुवर्तुलम छेदता छेदमा छेदमारण करम षडस्त्रकम पद्मकुंड विहा भवेत वृष्टि कारकम रोग शांति कर मष्ट कोणकम। अथ वर्ण भेदेन कुंड भेदम आह चतुरस्त्रम विप्राणाम राग्यामिह वर्तुलम कुंडम वणिजा धर्म शशांकाकारम त्र्यस्त्रम तु शूद्राणाम चतुरस्त्रम सर्वेषां प्रशस्तमिति केचि दाहुराचार्याः विशेष विषय जिज्ञासुभिः पुरस्तर्जार्णवो विलोकनीयः। पारिभाषिक पदानि अर्धचंद्रकुंडम नाम वृत्तार्थम समबाहुकम् समैः भुजैः निर्मितं क्षेत्रं समबाहुकम् त्रिभुजं त्रिभिः भुजैः निर्मितं क्षेत्रं त्रिभुजं कथ्यते। चतुर्भुजं यत् चतुर्भिः भुजैः निर्मितं क्षेत्रं तत् चतुर्भुजं कथ्यते। वर्गः समद्विघातः वर्गः कथ्यते। वर्गक्षेत्रं नाम यत्र सर्वे भुजाः समानाः सर्वे कोणाः समकोणाः स्युः तत्क्षेत्रं वर्गक्षेत्रं कथ्यते। तत्र पाठस्य वृत्तचित्रं अत्र समक्षे अवलोकनीयम्। अत्र वृत्ते अ क च घ ग षडस्त्रकुण्डम् अस्ति। षडस्त्रकुण्डस्य केन्द्रं के बिन्दौ अस्ति। यतः वृत्त षडंश पूर्णज्या व्यासार्ध समा भवति अतः के अ इति तुल्यम् अस्ति अ क इत्यस्य पुनश्च तत्तुल्यमेव के च इत्यादि ज्ञेयम्। अथ श्लोकः उच्यते। अथ वृत्तकुण्डे व्यासानयनं तत्र उक्तम् अष्टघ्नात् फलवर्गाच्च पञ्चभक्तात् पात्पदम् अभीष्टे वर्तुले कुण्डे व्यासमानं प्रजायते। अत्र उपपत्तिः एवं ज्ञातव्या। तत्र व्यासः तथा परिधिः अत्र वृत्ते प अस्ति। तत्र व्यासवर्गात् दशगुणात् मूलं परिधिः भवति इति अत्र सूत्ररूपेण उपलभ्य द्रष्टव्यमस्ति। ततः वृत्तक्षेत्रफलं तत्र फ बिन्दौ अस्ति। तत्र व्यासः यदि व्यासवर्गात् दशगुणात् तन्मूलात् सङ्गुण्य चतुर्भिः यदि विभज्यते तदा तत्र स्वरूपम् अन्ते भवति। व्यासस्य चतुर्गुणितः घातः समं भवति व्यास चतुर्गुणित घातः पञ्चगुणितः ततश्च अष्टभिः यदि विभज्यते तदा व्यासस्य मानं जायते। फ वर्गः गुणितः अष्टेन तथा च पञ्चभिः विभज्य यदि तस्य मूलस्य मूलं गृह्यते तदा व्यासमानं जायते इत्युपपन्नम्। आसन्नमूलग्रहणात् व्यासः सप्तासु संमितः एकहस्ते तथा द्व्यादि हस्ते स्वस्वफलक्रमात्। अत्र युक्तिः यतः एकहस्तजात्मक क्षेत्रफलात्मके वृत्तक्षेत्रे फलं भवति पञ्च सप्त षट् अंशाः। पश्यताम् अत्र तत्र स्वरूपम् अस्पष्टम् अस्ति। अथ च अर्धचन्द्राकृतिकुण्डव्यासानयनम् अत्र ग्रन्थे एवम् उच्यते। द्वात्रिंशत् गुणितात् पञ्चभक्ताच्च फलवर्गतः मूलं दलेन्द्राभे
व्यासमानं प्रजायते, इत्यनेन व्यासमानं कथितं। जलेन्द्र भागे अर्धचंद्राकारे अर्थात अर्धवृत्ते कुंडे फलवर्गतः अर्थात वृत्तार्ध फलवर्गतः तत्र शेषम् स्पष्टमस्ति। अत्र उपपत्तिः अवलोक्यताम्। अत्र भट्टोक्ता उपपत्तिः एवमस्ति, व्यासवर्गात् उक्तमपि सूर्यसिद्धान्ते अपि उक्तं, व्यासवर्गात् दशगुणात् पदं भूपरिधिर्भवेत् इत्येव तत्र भवता अवलोक्यते। अतः फलं भवति वृत्तपरिधि गुणित, यदि गुणिते गुण्यते व्यासा व्यासेन तथा च चतुर्भिः विभज्यते तदा वृत्तस्य फलं जायते। एवम् अन्यत् अपि स्वरूपम् अत्र उपपत्तिरूपेण द्रष्टुं शक्यते। तत्र अन्ते वृत्तक्षेत्रम् अस्य अर्धम् अर्धवृत्तफलं जायते। अथ च वृत्तफलम् अपि तत्र अवलोक्यताम्। तत्र अस्पष्टतया उपपत्तिरूपेण गणितं प्रदर्श्यते, उपपत्तिः प्रदर्श्यते। एवं क्रियमाणे सति उपपद्यते व्यासा व्यासमानं, माने एवं उपपन्नं सर्वं व्यासानयनम् इति। अथ श्लोकः पुनः अवलोक्यताम्। आसन्नमूलग्रहणादङ्गुलान्यष्टवह्नयः व्यङ्गुलानि दश व्यासश्चैकहस्तार्धचन्द्रके। अर्थात् एकहस्तात्मकार्धचन्द्रकुण्डे व्यासः भवति त्रयः अष्ट, अर्थात् अष्टत्रिंशत्। पुनश्च व्यासवानं तत्र दश। अत्र युक्तिः अस्ति, तत्र पूर्वश्लोकोक्त्या व्यासस्य मानं यथा भवति तत् स्पष्टं भवता इदानीम् अवलोक्यते। अत्र फलवर्गस्य मानं पञ्च सप्त षट् इति स्पष्टं परिलक्ष्यते। तत्र पुनः व्यासमानम् अपि अवलोक्यते। अन्ते त्रयः अष्टौ तथा च दश, अर्थात् दशाधिक अष्टत्रिंशत् तथा च दश इति मानं जायते, अतः उपपद्यते। तदनन्तरम् अथ समत्रिभुजकुण्डे व्यासानयनं कथितं। तत्र अवलोक्यतां क्षेत्रं तथा अ ग त क इति वृत्तम् अस्ति। तत्र केन्द्रम् अस्ति रबिन्दौ। पुनस्तत्र त्रिभुजं निर्मीयते। अथ च अग्रे अवलोक्यतां समत्रिभुजकुण्डस्य फलवर्गो नात्र पाहतः त्रिभक्तस्तत्पदान्मूलं भुजः स्यादथ तत् स्यादथ तत् कत्रति स्वत्रिंशयुक्ता कार्या व्यासः स्यात् तत्पदं तिह। अत्र अ क ग समत्रिभुजम् अस्ति, अथ अनया युक्ता अ क क ग भुजयोः समद्विभागं विधाय ताभ्यां ताभ्यां क त लम्बरेखे स्व स्वभुज सम्मुख कोणगामिन्यौ भवतः। अन्यथा समभुजत्वेन न स्यात् तेन क ग भुजोपरि अकोणात् कृतः अच लम्बः क ग भुजार्धमेव करिष्यति। तत्र क च तथा ग च तुल्यौ स्तः। एवं गबिन्दोः अक भुजोपरि कृतो लम्बः गल तुल्यः अक भुजार्धं करोति, ततः अल लक तुल्यं। परन्तु त्रिभुजोपरि स्थित वृत्त व्यासार्धं तु र अ तथा र ग तथा र क तथा र त इति सर्वे समाः सन्ति। अथ च उपरिस्थितत्वात् अत्र स्वरूपं पश्यते, तत्र स्पष्टं भवता अवलोक्यते। तेन अ त क त्रिभुजे कर्णः, अ त व्यासार्धभुजः तथा च त क तुल्यम् अस्ति व्यासार्धस्य, पुनश्च को इति तुल्यम् अस्ति भुजस्य, अच एवं वस्तुतः सर्वमपि स्वरूपम् अत्र स्पष्टं भवता द्रष्टुं शक्यते।
एवं ही अतः अत अत्र व्यासमानम अस्पष्टम भवता इदानीं दृश्यते यत् उपपद्यते एवं इत्यारभ्य व्यासः स्यात् तत्पदं तुह अत्र अक च त्रिभुजे अक वर्गात् यदि कौच वर्गः विशोध्यते तदा अचमानं जायते अच वर्गः समागच्छति एवं भुजवर्गः तुल्यम् अस्ति भुजवर्गस्य चतुर्थः भागः तत् पुनश्च सर्वमपि स्वरूपं त्रिभुज फलवर्गः अस्पष्टं परिलक्षते अतः एवं विलोमेन तत्र पुनः सर्वम् अपि उपपद्यते सर्वं भवता इदानीं स्पष्टं परिलक्षते अथ तदेव आह नृपघ्ना फला नृपाघ्नाद् वा फलाद् वर्गो भैर्हृतस्तत् पदात्पदं व्यासमानं भवेत् तत्र चैकहस्ते भुजो भवेत् कुण्डे षडङ्गुलादिको व्यासश्चासन्न पादतः किल अत्र पूर्वश्लोकोक्ताः सर्वं सर्वेपि इदानीम् अत्र स्पष्टतया परिलक्ष्यन्ते तथा च तत्कृतिः स्वत्र्यंशजुता इत्यादिना व्यासवर्गमानं प्रजायते एवं च व्यासमानं तत्र स्पष्टं परिलक्ष्यते पुनश्च समीकरणम् अवलोक्यते अन्ते च व्यासस्य मानम् उपपन्नं जायते अनन्तरं द्वितीययोनिकुण्डे व्यासभुजयोः आनयनं प्रतिपादितम् अस्ति तत् एवमस्ति अथवा स्वत्थपत्राभे योनिकुण्डे फलं तु यत् षष्टिवर्गगुणादस्मात् त्रिद्विदन्तैर्हृतात्पदं व्यासमानं भवेन्नूनं तद्वर्गार्धपदं भुजः हस्तयोनौ व्यासमानमिदं बहुरयं सदा एवम् अत्र एकं वर्गक्षेत्रं तद् बहिर्वृत्तार्धवृत्तं चेति तेन वृत्तफलं यदि वृत्तक्षेत्रफलेन योज्यते तदा योगफलं जायते तत्र वृत्तफलस्य मानम् अपि स्पष्टं भवता इदानीम् अवलोक्यते तत्र व्यासवर्गं वर्गक्षेत्रोपरिगत वृत्तक्षेत्रव्यास वर्गश्च अत्र समागच्छति इदानीं भवान् प्रत्यक्षम् अवलोकयति अथ च पुनः हरभाज्ययोः अनेन अपवर्तितौ तदा फलस्य मानं जायते तदपि इदानीं भवान् द्रष्टुं शक्नोति अस्य पुनश्च अन्ते अस्य मूलं व्यासः इति उत्पन्नं भवति अथ हस्तयोनौ किन्तु एकहस्तात्मक फलवति योनिकुण्डे व्यासस्य व्यासवर्गस्य मानम् इदानीं भवता अवलोक्यते तत्र व्यासमानम् अपि आगच्छति एवं भुजमानम् अपि अन्ते आगच्छति तत्र सप्तदश षट् पञ्चाशत् इति तत्र अवलोकयति भवान् तदनन्तरम् अथ षडस्त्रकुण्डस्य भुजानयनम् उच्यते श्लोकः अस्ति एवं षडस्त्रकुण्डस्य फलवर्गोभिसङ्गुणः भैर्हृतस्तत्पदान्मूलं भुजमानं प्रजायते तत्र क्षेत्रं वृत्तात्मकं क्षेत्रं भवता इदानीम् अवलोक्यते तत्र वृत्तमस्ति अ क च ज घ ग तत्र केन्द्रमस्ति के ततश्च यथा वृत्तान्तः पाति समकोणकं कुण्डम् अक ज च ज घ ग केन्द्रम् अस्ति तत् वृत्तकेन्द्रं यतः वृत्तषडंश पूर्णज्या व्यासार्धसमाभवति अतः के अ इति अक तुल्यं पुनश्च तदेव के च तुल्यम् इत्यादि अके के क तुल्यम् अस्ति पुनः के बिन्दोः अक भुजोपरि यदि लम्बः क्रियते तदा केल इति जायते तेन अल इति लक तुल्यं पुनश्च एवं केल बराबर केल इति तुल्यम् अस्ति के अ वर्गात्
यदि औल वर्ग विशुद्ध थे तस्य यदि मूलम गृह्यते एवं यदि स्वरूपम पश्यते सर्वमपि तदा अन्ते अकेक त्रिभुज पलम आगच्छति केल यदि अक इत्यनेन संगुण्यते तथा द्वाभ्याम यदि विभज्यते एवं अन्ते तस्य मानम अस्पष्टम भवान अवलोकयितुं शक्नोति परंतु एतन्मितानि षट त्रिभुजानि सम षडस्त्र कुंडान तर अन्ते तेन षडस्त्र फलम इति तुल्यं भवति त्रिभुज फलस्य षड्भिः संगुणेन एवं अत्र भवान उपपत्तिं समक्षं पश्यत्येव तत्र यथा इदानीं सर्वमपि स्पष्टं प्रतीयते षड्व तत्र फलमस्ति फलवर्गः अस्ति एवं सर्वेषां स्वरूपम् अत्र स्पष्टं प्रतिपद्यते अन्ते च भुजस्य वर्गस्य वर्गा भुजस्य मानम् अपि अत्र स्पष्टम् आगच्छति एवम् उत्पन्नं सर्वं जायते अथ समपञ्चाश्रकुण्डे फलाद् व्यासानयनं प्रतिपाद्यते अनन्तरं तत्र आचार्यः श्लोकरूपेण कथयति तत् फलं पञ्चाश्रकुण्डोत्थं खनागेन्दुगुणं हृतं नगाभ्रभूमिभिर्लब्धात् पदं व्यासो भवेदिह शून्यं पञ्चाग्नयो भूपाः गुणः सावयवस्त्वयं तद्गुणो व्यास एवात्र भुजः स्याद् गणितेन वै अथैक हस्त पञ्चाश्रये आसन्न पद तस्त्विह व्यासो भुजो भवेन्नून मथ सप्ताश्र कुण्डके पश्यन्तु इदानीम् अत्र क्षेत्रम् अ क घ इति वृत्तमस्ति तत्र वृत्तस्य केन्द्रमस्ति के तथा च तत्र अन्तः चतुर्भुजम् अपि निर्मितमस्ति अत्र उपपत्तिः अस्ति अ क न घ पञ्चाश्रे तथा च भुजमानं तत्र अक अस्ति पुनश्च तत्र उत्पत्तिः सर्वम् इदानीम् अवलोक्यताम् अत्र समक्षे अस्ति ज्या वर्गात् षट्त्रिंशत् गुणितात् यदि कोज्या वर्गः षट्त्रिंशत् गुणिते तत्र द्वाभ्यां विभज्यते एवं च सर्वम् अत्र वक्तुं न शक्यते इदानीं भवान् स्पष्टतया समक्षमेव पश्यतु इदं पञ्चगुणं सकल पञ्चास्त्रफलं जायते अन्ते तत्र फलं तत्र तस्य फलस्य स्वरूपम् अपि अत्र स्पष्टमस्ति एवम् अत्र त्रिभज्यया सङ्गुणिते क्रमेण द्विशैलषड्वह्नि लवज्यके स्तः इति अत्र अवलोकितुं शक्यते तत्र भट्टीयटीकास्थ पद्यबलात् ज्यामानं पुनश्च तत्र फलमानम् आगच्छति एवं तत्र सर्वमपि भवद्भिः अवलोकितुं शक्यते अत्र विलोमेन व्यासवर्गमानम् अपि जायते पुनश्च व्यासमानम् आगच्छति एवं पूर्वोक्तं पद्यम् उत्पन्नं जायते अथ सप्ताश्रकुण्डे व्यासभुजयोः आनयनं प्रतिपादयति आचार्यः तत्र श्लोकः अस्ति फलात् शून्याम्बरार्काघ्नात् भूद्विनागहृतात् पदं व्यासो भवेद्धि सप्ताश्रे भुजयोप्येवं ततः सप्ते शून्यं षड्विंशतिर्भूमिः षड्वाणागुणकोस्त्वं तदघ्नव्यासो भुजश्चात्र दुर्व्यासौ चैकहस्तजौ पुनश्च अत्रापि उपपत्तिः द्रष्टुं शक्यते भवता यत् समसप्तास्त्रके भुजः तत्र एवं सर्वं माने तत्र मानमस्ति पूर्णज्या मानमस्ति पुनश्च षष्टित्रिज्यायां तत्र यत् मानं भवति अथ च इष्टसप्तार्ध व्यासार्धे भुजमानम् अपि तत्र आगच्छति अन्ते च व्यासमानं समागच्छति तत्र क्षेत्रम् अपि द्रष्टुं शक्यते
उ ई अ ग इति क्षेत्रम अस्ति, पुनः तत्र उपपत्ति ही द्रष्टुं शक्यते। अत्र आदौ अ ग इ समत्रिभुज समत्रिबाहुकम् त्रिभुजं कृत्वा ततो भुजत्रय मध्यात् बहिर्भागे भुजार्धव्यासार्धेन वृत्तानि कृत्वा कस्यापि वृत्तार्धस्य यथा ग उ इ वृत्तार्धस्य उ मध्यात् उ ग उ इ रेखे कार्ये तदा ग न उ इ न उ वृत्तखण्डं संभाज्य शेषं उ क उ ग क अ घ अ ध इ अश्वत्थदलाकारं योनिकुण्डं जायते। एवं सारांशरूपेण वक्तुं शक्यते यत् समकर्ण समकर्ण समचतुर्भुजक क्षेत्रफलं हि तद्भुजः तत्कर्णो व्यासः इति तावत् सुप्रसिद्धम्। तुल्यभुजयोः वर्गयोगो हि द्विभुजवर्ग वर्गः जायते, स तु द्विगुणफलतुल्यस्तत्पदं कर्णः, फलमूलं तु भुजः इति उत्पन्नम्। पुनश्च अथ वृत्तफलं तु व्यासवर्गात् पञ्चगुणात् अष्टहृतात् मूलतुल्यम् इति तद्विलोमतः व्यासः जायते। अथ च अर्धचन्द्रकुण्डं तु वृत्तार्धं, तत्र द्विगुणफलं वृत्तफलं प्रकल्प्य तदर्धमर्धवृत्तं स्वफलं स्यात्। अतः अर्धचन्द्रे व्यासः द्विगुणफलात् साध्यः, द्विगुणफलवर्गः तुल्यं भवति फलवर्गं यदि चतुर्गुणितं क्रियते। अथ च अष्टघ्नः, तत्र फलवर्गं यदि द्वात्रिंशत् इत्यनेन सङ्गुण्यते पुनश्च पञ्चभिः विभज्यते तदा अस्य मूलमूलं व्यासः इति उपपद्यते। अथ च समत्रिभुजकुण्डफलं, तत्रापि फलमानम् अवलोक्यते भवता, तत्र विलोमेन अत्र फलवर्गः निपातः त्रिभक्तः तन्मूलमूलं भुजः इति उत्पन्नम्। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।